यथा अस्माकं गणितपुस्तके एकाचमे इति अनुवाकः अस्ति, विज्ञानपुस्तके अग्निर्मूर्धा इति मन्त्रमस्ति। यथा अस्माकं गणितपुस्तके अपि वैदिकगणितः अपि अस्ति। वेदाः मध्ये वेदे भक्ति अस्ति तथा मुक्ति अस्ति, वेदे भक्ति अस्ति तथा मुक्ति अस्ति। अस्य कारणे अस्माकं वेदः आवश्यकमस्ति, अस्य कारणे अस्माकं संस्कृतिः आवश्यकमस्ति। धन्यवादः। जयतु भारतं, जयतु। अधुना अहं सचिन शर्माणं निवेदयामि स्वमधुरगीतेन अस्य कार्यक्रमस्य शोभां वर्धयति। नमस्सभायै साध्यक्षायै परमादरणीयाः अस्माकं गुरुचरणाः तथा च प्रियमित्राः अहं नमामि। यदि अद्य अहं संस्कृतमध्ये एकं गीतं गायामि, यदि त्रुटिर्भवति तर्हि क्षमस्व। नमामि शमीशान निर्वाणरूपं, नमामि शमीशान निर्वाणरूपं, विभुं व्यापकं ब्रह्म वेदस्वरूपं, निजं निर्गुणं निर्विकल्पं निरीयं, निजं निर्गुणं निर्विकल्पं निरीयं, चिदाकाशमाकाश वासं भजेऽहं, निराकारमोङ्कार मूलं तुरीयं, निराकारमोङ्कार मूलं तुरीयं, गिरा ज्ञानगोति तमीशा गिरीशं, करालं महाकाल कालं कृपालं, गुणागार संसार पारं नतोऽहं, तुषारातिशङ्काश गौरं गभीरं, तुषारातिशङ्काश गौरं गभीरं, मनोभूतकोटि प्रभाषि शरीरं, स्फुरन्नोलिकल्लोली नीचारुगङ्गा लसद्भागवालेन दुकण्ठे भुजङ्गा। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। अधुना प्रिंस शर्माणं समूहेन निवेदयामि यत् पञ्चाकर्त्र्य स्वनाटकेन अस्य कार्यक्रमस्य शोभां वर्धयन्तु। अग्रिमः आयुष शर्माणः। हे गौरी, मम पुस्तकं दत्तान्। आम्, अस्तु स्वीकुरुताम्। धन्यवादः। भवती पुस्तकम् अपठित्वा? आम्, पुस्तकम् अतीव उपयोगी वर्तते। एकपादमह्यम् अतीव अलोचत्। एतत् भवान् एकवारम् अधीताम्। तर्हि अहमपि एतत् पाठं पठिष्यामि। तर्हि एतत् पाठस्य नाम कृत्वा श्रद्धवान् लभते ज्ञानम् इति पाठः। आम्, तर्हि अहमपि पाठशालां गच्छामि। अस्तु, तर्हि पुनः मिलामः। आम्।
सहनावतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। कल्याण मास्तां वतध्वं यशोरभद्वम् आदौ देवीं सरस्वतीं वन्दध्वं तदनन्तरम् अहम् अध्यापयिष्यामि। तिष्ठन्तु। अस्तु भवन्तः स्व अद्य दिने अहम् एकं श्लोकं पाठयामि। आं गुरुवर्य। अपि स्वर्णमयीलङ्कां न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। ये जो स्वर्ण जैसी लंका है वो नहीं चाहिए मुझे लक्ष्मण। जो अपनी जननी है, जो अपनी जन्मभूमि है, वह स्वर्ग से भी अधिक ऊपर है। सहनावतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। धन्यवादः। जय भारतम जय संस्कृतम। निवेदयामि यत्मञ्च आगत्य स्वकीयवाचनेन अस्य कार्यस्य शोभां वर्धयन्तु। अग्रिमः पवनः। अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। नमः सभाभ्यः सभापतिभ्यश्च गुरुवर्येभ्यश्च नमो नमः। मम नाम आयुषः कृष्णयजुर्वेदीयोऽहम्। अद्य स्वातन्त्र्यदिनोत्सवस्य हार्दाः शुभाशयाः प्रसारयामि। भवन्तः सर्वे जानन्त्येव अद्य स्वातन्त्र्यदिनोत्सवः अस्ति। तदानुभूतम् अद्य अस्मिन् मञ्चे अहं संस्कृति इति विषये भाषणं वदामि। यदि त्रुटिर्भवति तर्हि क्षमस्व। अस्माकं संस्कृतिः अर्थात् भारतीयानां संस्कृतिः बहु प्राचीनतमा अस्ति। सर्वेषां संस्कृतीनां प्राचीनतम विशेष अस्माकं संस्कृतिः एव अस्ति। संस्कृति अस्मान् बहूनि नीति बोधयन्ति तथा संस्कारं बोधयन्ति। सर्वे जनाः न जानन्ति अस्माकं संस्कृतिः कीदृशं महत्त्वपूर्णः अस्ति। अस्माकं संस्कृतिः सर्वेषां कृते भारतीयानां कृते गौरवान् विषयः अस्ति। सर्वे जनाः स्वसंस्कृतिं त्यक्त्वा विदेशे गच्छन्ति, अन्यत् कोऽपि संस्कृतिमध्ये भवन्ति। एतादृशं किमर्थम् अस्माकम् एतादृशं कुर्वन्ति चेत् अस्माकं भारतस्य विकासं कथं भवति। सर्वे जनाः न जानन्ति अस्माकं संस्कृतिविषये, तस्मात् एतादृशं कुर्वन्ति। तस्मात् अस्माकं परमपूज्य गुरुदेवः संस्कृतिविषये बहूनि कार्यं कुर्वन्ति। अस्माकं गुरुकुले अपि वयं संस्कृतिरक्षणाय एव कार्यं कुर्वन्ति। सर्वे जनाः विदेशे गच्छन्ति, ते न जानन्ति अस्माकं राज्ञः राम
पूर्ण स्वर्णमयी लङ्का अपि विजय कर्तुं ते समर्थाः अभवन्, तथापि ते तत् लङ्कोपरि शासनं न कृतवान्। किमर्थं? संस्कृतिः अस्माकम् एतादृशम् आसीत्। अधुना एव अस्माकं नाटके एकं श्लोकः आगतः अभवत्। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अर्थात एतादृशी विशाल रमणीय अपि स्वर्णमयी लङ्का मां न रोचते लक्ष्मण। मम कृते तु मम जननी तथा मम जन्मभूमि स्वर्गात् अपि श्रेष्ठः अस्ति। एतादृशम् अस्माकं संस्कृतिः आसीत्, अस्माकं संस्कारः आसीत्। तस्मात् वयं राज्ञः रामं पुरुषोत्तमरूपेण तान् बोधयन्ति। एतादृशे संस्कारः आसीत्। किमर्थम् आसीत्? तत् समये अस्माकं संस्कृतेः रक्षणम् आसीत्, परन्तु अधुना नास्ति। सर्वे जनाः विदेशे गच्छन्ति स्वभारतं त्यक्त्वा। किमर्थं गच्छन्ति सर्वे विदेशे? श्रीरामः सम्पूर्णलङ्कोपरि विजय प्राप्त्वा अपि एतादृशं कार्यं न कृतवन्तः। स्वजननी स्वजन्मभूमिं नत्वा ते अयोध्या आगतवन्तः। किमर्थं? स्वसंस्कृतिकारणेन संस्कारः आसीत् तादृशम्। एतादृशं संस्कारः आसीत् अस्माकं राज्ञः रामसमीपे। किमर्थम् आसीत्? तत्समये अस्माकं संस्कृतेः रक्षणः आसीत्। सर्वे जानन्ति विदेशे एव स्वर्गः अस्ति, विदेशे स्वर्गः अस्ति, विदेशे एव सर्वम् अस्ति। तत्रतः सर्वे जनाः विद्वानः अस्ति। अस्माकं संस्कृतेः अग्रे कस्यापि संस्कृतिः अग्रे नास्ति। अस्माकं संस्कृतिना कोऽपि। तस्मात् वदामि, संस्कृतिं त्यक्त्वा अन्यत् संस्कृतिमध्ये न गच्छतु। विदेशस्य वैज्ञानिकाः अधुना ज्ञातवान् यत् जलः अपि अस्माकं वार्ता श्रोतुं शक्यते, अस्माकं विचारं श्रोतुं शक्यते। अर्थात् वयं किमपि विचारं कृत्वा जलं पिबामश्चेत् तत्सर्वं जलमाध्यमेन अस्माकं शरीरे एव आगच्छति। एतादृशं ज्ञानमयी वार्ता अस्माकं ऋषयः पुराकालेन ज्ञातवन्तः समर्थाः आसन्। तस्मात् सर्वे ऋषयाः कलशे उदकम् अर्थात् जलं स्थापित्वा पूजनादि अर्चनादि कार्यं कृतवन्तः। तत् उदकं प्रोक्षणं कृत्वा तथा तत्र उदकं तीर्थरूपेण गृहीत्वा शरीरशुद्धि कृतवन्तः। एतादृशं महान् संस्कृतिं त्यक्त्वा सर्वे जनाः विदेशे गच्छन्ति। किमर्थं गच्छन्ति अस्माकं संस्कृतिं त्यक्त्वा? सर्वे जनाः न जानन्ति अस्माकं संस्कृतिः बहु महानः अस्ति। सर्वे जनाः जानन्ति संस्कृतिः किं? संस्कृतिः अस्माकं वाङ्मयः, अस्माकं श्रुति स्मृति वेद पुराण इत्यादि। एकं श्लोकमपि अस्ति, अङ्गानि वेदाश्चत्वारो मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रं च विद्याह्येताश्चतुर्दश। अर्थात् अस्माकं चत्वारि वेदाः, षडङ्गानि, पुराणानि 18, अस्माकं षड् दर्शनानि, अस्माकं न्यायमीमांसा धर्मशास्त्र आदि एते सर्वे अस्माकं संस्कृतिः अस्ति। अस्माकं संस्कृते सर्वम् अस्ति। विदेशस्य एल्बर्ट् ऐन्स्टैन् वैज्ञानिकः अपि अस्माकं संस्कृतिं सम्यक् उक्तवन्तः। ते उक्तवन्तः, यदा अहं कोऽपि प्रश्नस्य उत्तरं न स्वीकर्तुं शक्नोमि, प्रश्नस्य उत्तरं शोधितुम् असमर्थः भवामि, तदनन्तरम् अहम् उपनिषदानां समीपे गच्छामि। तत्रतः अहम् उत्तरम् अवश्यमेव प्राप्तुं शक्नोमि। एतादृशम् अस्माकं महान् संस्कृतिं त्यक्त्वा सर्वे जनाः विदेशे गच्छन्ति। किमर्थम्? सर्वे जनाः अस्माकं भारतं त्यक्त्वा विदेशे गच्छन्ति चेत् भारतस्य किं भवति? एतादृशं किमर्थम्? अस्माकं क्रान्तिकारिजनाः स्वबलिदानेन भारतं स्वतन्त्रं कृतवन्तः। अस्माकम् अपि यत् कर्तव्यम् अस्ति, यत् अस्माकम् अपि
कर्तव्यः अस्ति यत् भारतः अग्रे गमनीयम् इति। सर्वे जनाः अधुना वदन्ति भूरक्षणं कुर्वन्तु। अस्माकं वेदे भूमिं मातरं वदन्ति। अथर्ववेदे मन्त्रः अस्ति माता भूमिः पुत्रोऽहं पृथिव्या, अर्थात् भूमि अस्माकं माता अस्ति, वयं तेषां पुत्रः स्मः। वयं सर्वे जनाः वदन्ति अधुना वायुप्रदूषणं न कुर्वन्तु। अस्माकं वेदे तु तत्समयेन उल्लेखः अस्ति नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि। अर्थात् वायुं नमस्कारं कृत्वा सर्वे वदन्ति स्म ऋषय यत् वायु भवान् एव ब्रह्मा अस्ति, अस्माकं रक्षणं कुर्वन्तु इति। पर्यावरणविषये अपि अस्माकं वेदे बहु वाक्यानि सन्ति। यथा द्यौः शान्तिरन्तरिक्षगुं शान्ति इत्यादीनि सर्वेषां मन्त्राणां बोधयन्ति अस्मान् कृते। तदनन्तरम् अस्माकं संस्कृतिः इतोपि अग्रे अस्ति, सर्वेषां वैज्ञानिकानाम् अपि अग्रे अस्ति। सर्वे जनाः पुराकाले विदेशतः विक्रमशिला विश्वविद्यालयेषु नालन्दा विश्वविद्यालयेषु पठनार्थम् आगच्छन्ति स्म, परन्तु अधुना सर्वे जनाः विदेशे गच्छन्ति, अत्र पठन्ति तत्र गच्छन्ति इति एव सर्वेषां कार्यः अस्ति। अस्माकं स्वर्णचटिका आसीत् भारतः। किमर्थं? तत्समये अस्माकं संस्कृतेः रक्षणम् आसीत्, अधुना रक्षणं नास्ति। तस्मात् अस्माकं स्तरः अधिकः अभवत्। तस्मात् वदामि संस्कृतिं न त्यजतु। जरतु भारतं, जरतु संस्कृतम्। खून से खेलेंगे होली अगर वतन मुश्किल में है, सरफरोशी की तमन्ना अब हमारे दिल में है। देखना है जोर कितना बाजुए कातिल में है, बाजुए कातिल में है। सखिया गीत गायने रस कार्यक्रम से प्रोत्साहन। नमस्ते साक्षाय परमादरणीयाः सम्माननीयाः अतिथिवर्याः तथा च गुरुवर्याः तथा च मित्रः नमामि। अद्य अहम् एकं गीतं गायामि, यदि त्रुटिः भवति तर्हि क्षमस्व। कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं, वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं। स्थाने स्थाने भारत देशे सदने सदने संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। मुनिजनवांछा कविजनवांछा प्रियजनवांछा संस्कृतं, मुनिजनवांछा कविजनवांछा प्रियजनवांछा संस्कृतं। वदने वदने कार्यक्षेत्रे वार्तालापं संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। धन्यवादः। जयतु भारतं, जयतु संस्कृतं। बहु श्रवणीयप्रस्तुतिः प्रदत्तं मम मित्रेण। अधुना अहं
वेदान्तं निवेदयामि यत्मञ्च आगत्य वेल्पिडं कुर्वन्तु नाटकं कुर्वन्तु निवेदनम् आगच्छति करतलध्वनिना ठीक है, मत पूछो। किसके किसके 3 Yoy. Open up. Open up. One. Kick. 1, 2, 3. Kick. Middle punch. Kick. Upper punch. Kick. Kick. किसके 3 योर